प्रभातम। मम नाम गौहर है अस्ति। अद्य अहम् सिक्किम दार्शनिक स्थले वाक्य निर्माण करूंगी। इदं चित्रम् उद्यानस्य अस्ति। अत्र एकः व्याघ्रः अपि गर्जति। अस्मिन् चित्रे बुद्ध प्रतिमा अस्ति। प्रतिमा परितः पर्वतः सन्ति। नद्याः पर्वतात् अधः वहति। इदं चित्रं देवालयः अस्ति। अत्र द्वौ बालकौ स्तः। चित्रे फोडोन मोनास्ट्री अस्ति। अत्र दो बालिके अपि स्तः। अत्र पर्वतौ स्तः। अस्मिन् चित्रे दुब्दी मोनास्ट्री अस्ति। त्यौ त्याहे बहवः संतः सन्ति। देवालयं परितः वृक्षाः सन्ति। अत्र अनेकाः जनाः सन्ति। इदं चित्रं रेबन्टे अस्ति। अत्र त्रयः भवनानि सन्ति। धन्यवाद।